బహు కష్టాం మానవ గత మానవ గతా ఏ ఏ దోషా ఏ ఏ గుణా వర్తంతే తేషాం తథైవ సజ్జీకృత్వా వర్ణనం కృతం వ్యాస భగవత. ఏవమేవ బుద్ధిరూపం ఏతత్ మహాభారత మహాకావ్యం భవతి ఇతి మన్యే మే అభిప్రాయః ఏవం. ప్రథమతః రామాయణం మనస్వరూపిణి రామాయణ కథ, ద్వితీయం మహాభారతం జయాక్ష్యం మహాకావ్యం తత్ బుద్ధిస్వరూపి, ఏవం భాగవతం శ్రీమద్భాగవతం. ఏతదు కృష్ణ కృష్ణలీలాతరంగ మహానదీ, ఏవమేవ నిగమకల్పతరోర్గళితం ఫలం శుకముఖాత్ అమృతద్రవ సంయుతం పిబత భాగవతం రసమాలయం ముహురహో రసికా భువి భావుకాః. అత్రాపి బహవః భావుకాః భావుక సార్వభౌమాః భాగవతాః విద్యంతే. ముహురహో భువి భావుకాః నిగమకల్పతరోర్గళితం ఫలం శుకముఖాత్ అమృతద్రవ సంయుతం అమృతద్రవ సంయుతం ఏతత్ మహాభాగవతం. రసమాలయం ఇతి ఉక్తం వ్యాసేన భగవత. రసాలయం తెలుగు భాషాయాం మామిడి రసాలు ఇతి దాక్షిణాత్యై ప్రాయేణ భుజ్యతే. తీయ మామిడి పండు. ఏవం పిబత భాగవతం రసమాలయం ముహురహో రసికాః భువి భావుకాః. భావుకాః భుంజంతు ఇతి న ఉక్తం మహర్షిణా, పిబత ఇతి ఉక్తం. రసాలయం ఖలు ఏతత్ భాగవతామ్నాయం తదర్థం పిబత ఇత్యేవ తత్ర ధాతుః. కృపయా సర్వే మ్యూట్ భవంతు, విఘ్నః జాయతే. మోదే వదతు, అగ్రే గచ్చామి. ఏమం ఏవం ఆత్మనః స్వరూపీ భాగవతీ కథా. ఆత్మనస్వరూపం అత్ర ఆత్మస్వరూపః పరమాత్మా భగవాన్ శ్రీకృష్ణః అభివర్ణ్యతే. భాగవతే ద్వాదశే ద్వాదశసు స్కంధేషు భగవాన్ పరమాత్మా శ్రీకృష్ణ పరమాత్మా అభివర్ణ్యతే. అత్ర గ్రంథోయం అష్టాదశ సాహస్రీ భగవతాక్షః విరాజతే. అస్మిన్ శ్రీమద్ భాగవతే ప్రథమే స్కంధే ద్వాదశోత్తర అష్టశత సంఖ్యాకానాం శ్లోకానాం సన్నివేశః వర్తతే. ఏకోనవింశతి అధ్యాయాః ప్రవర్తంతే అస్మిన్ భాగవతే. అర్థోయం బ్రహ్మసూత్రాణాం భారతార్థ వినిర్ణయః గాయత్రీ మంత్రరూపోయం మంత్రరూపోసౌ ఏవం గరుడపురాణే కథితం. అర్థోయం బ్రహ్మసూత్రాణాం బ్రహ్మసూత్రాణాం అర్థః ఏవ భాగవతం భవతి. అర్థోయం బ్రహ్మసూత్రాణాం భారతార్థ వినిర్ణయః భారతే ఏ ఏ అర్థాః చతుర్విధ పురుషార్థాః ప్రతిపాదితాః అత్ర చతుర్విధానాం పురుషార్థానాం సన్నివేశః కల్పితః. పునః ప్రపంచేన సప్రపంచం ప్రతిపాదితాః వ్యాస భగవత.
भारतार्थ विनिर्णयः गायत्री मंत्ररूपोऽसौ प्रप्रथमतः रामायणे गायत्री मंत्रे यानि अक्षराणि चतुर्विंशति लक्षणानि वर्तन्ते तानि विपञ्चीकृत्य प्रपञ्चीकृत्य भगवान् वाल्मीकिः भगवता वाल्मीकिना रचितं रामायणं महाकाव्यम्। अत्र तु रामायणार्थः एव पुनः रामायणार्थः कः गायत्रीमन्त्रपरः अयमेव अर्थः पुनः व्यासेन प्रतिपादितः द्वादशसु स्कन्धेषु। अत्र प्रथमस्कन्धः अस्माभिः स्वीक्रियते। प्रथमस्कन्धे के अंशाः प्रतिपादिताः इति चेत् नैमिषे अनिमिषक्षेत्रे सर्वे मुनयः एकत्र स्थित्वा सहस्रवत्सरपरिमितं दीर्घसत्रम् अकुर्वन् एकदा तत्सन्निवेशे पौराणिकं महापौराणिकं सूतं शौनकादयः शौनकाद्याः महामुनयः सर्वे आगत्य एवं पप्रच्छुः, स्वामिन् कथं मानवानां तरणं विद्यते, मानव जन्मनः साफल्यं कथं विद्यते, कथं भवति इति प्रश्नः तेषां। तदा सूत महाभागस्य समाधानमित्थं भवति पुरा शुकमहर्षिः पूर्वं शुकमहर्षिणा परीक्षित महाभागवतोत्तमाय किं कथितं तदेव मया उच्यते इति सूतपौराणिकेन उक्तं सर्वेभ्यः। एवं तत् प्रारप्स्यते अत्र श्रीमद्भागवते प्रथमस्कन्धे। नैमिषीय उपाख्याने ऋषिप्रश्नो नाम प्रथमोऽध्यायः, ऋषीणां प्रश्नः एवमेव, मानवजन्मनः कथं साफल्यं, कथं सिद्धिः, कथं मोक्षसिद्धिः इति। एवमेव सप्तसु दिनेषु कथं मोक्षसिद्धिः, किं यज्ञेन, किं दानेन, किं तपसा, किं पुराणश्रवणेन, कथं सप्तसु दिनेषु मोक्षप्राप्तिः इति परीक्षितस्य परीक्षित महाभागस्य प्रश्नः। एवं परीक्षितः प्रश्ने समाधानतया भागवतं भुवि संजातं, भागवतकलशः अमृतकलशः भुवि स्थापितः एवमेव, एवमेव तत्र भागवतमाहात्म्ये अपि वर्णितं, देवाः सर्वे आगत्य अमृतकलशं वयं ददामः, भवन्तः मानवाः ऋषयः सर्वे भागवतं ददन्तु, भागवतं ददतु भवन्तः सर्वे इति देवताभिः प्रार्थितमिति। परन्तु दातुं मानवाः नोत्सहन्ते, किमर्थमिति चेत् तत्र अमृतकलशात् भागवतामृतकलशः एव वरीयान् गरीयान् श्रेष्ठः, एवं न दातुम् इच्छवः मानवाः। मानवाः एवं धन्याः, व्यासेन भगवता एतत् कृतं, शुकमुखात् अमृतद्रवसंयुतं, शुकमुखात् शुकमुखसंस्पर्शनात् अमृतसंयोगः अभूत् तत्र भागवते। एवं शुकमुखात् अमृतद्रवसंयुतम् एतत्कारणात् सर्वे अमृतकलशात् अधिकं
वरीयांसं मन्यन्ते मानवाः सर्वे भागवतामृतकलशं ज्ञानिनः सर्वे अज्ञानिनः अपि एवं चिन्तयन्ति एवं नैमिषीय उपाख्याने ऋषिप्रश्नस्य परमऋषेः शुकमहर्षेः समाधानं परीक्षित राजेन्द्रस्य ततः शौनकादीनां प्रश्नस्य सूतस्य समाधानतया भागवतं लोके तत्र द्वितीय सर्गे भगवद अनुभाव वर्णनम् अनुभावो नाम माहात्म्यं भगवतः माहात्म्यं कीदृशं कथं भवति इति द्वितीय अध्याये उपवर्णितं तृतीय अध्याये भगवद अवताराणां वर्णनं भगवद अवताराः दश इति प्रसिद्धाः वर्तन्ते न केवलं दश अवताराः कपिलस्य अनेके इतरे अवताराः अपि अभिवर्णिताः भागवते विंशतेः अधिकाः अवताराः उपवर्णिताः भागवते एवं तृतीयस्कन्धे भगवदवतार अनुवर्णनं विद्यते चतुर्थे व्यासखेदः नारद आगमनम् अतीव प्रधानः अयम् अंशः व्यासः चतुर्णां वेदानां विभागं कृत्वा लक्षश्लोकात्मकं शतसाहस्र संख्याकं महाभारतं रचयित्वा तदनन्तरमपि अष्टादशानां पुराणानां प्रणेता अपि एतत् सर्वं कृत्वापि मनश्शान्तिं न लेभे व्यासः एवं दुःखितः आसीत् कदाचित् किमर्थमिति चेत् द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया एकवारं पुत्रा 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 इति आजुहाव व्यासः पुत्रं शुकं सः निस्सङ्गः असङ्गः महात्मा पुत्रः शुकनामधेयः सः पुरो गच्छति अयं तदनुसृत्य गच्छति व्यासः एवम् एकत्र सरोवरे स्नानम् अनुभवन्त्यः स्नानं कुर्वन्त्यः अप्सरसः सर्वे एनं दृष्ट्वा व्यासं सवस्त्रं वृद्धं वयसा ज्ञानेनापि बहुधा वृद्धं दृष्ट्वा सवस्त्राः अन्यत्र ते जग्मुः पुरतः शुकः गच्छत्येव तं दृष्ट्वा नाचलन् एताः सर्वास्त्रियः एतद्दृष्ट्वा किं लोकसङ्गः वर्तते मम किम् इति मनसि अतीव खिन्नः व्यासः तत्र एकत्र उपविष्ट्वा चिन्ताक्रान्तोऽभूत् यदा यदा सन्देहः समजायते तदा तदा सन्देहस्य समाधानं दीयते नारदेन महर्षिणा तदा नारदः आगत्य किमर्थम् आन्ध्रभाषायामपि पोतन इति महाकविः वर्तते अतीवसमीचीनतया तेन अभिवर्णितं धातवु भारतश्रुतिविधातवु वेदपदार्थजातविज्ञातवु काममुख्यविपुषट्कविजेतवु योगिनेतवु विनीतडवु इव चिलिञ्चि चल्लरे कातरु कैवडिं कातरः इव किं विभेषि कातरु कैवडिन् वगव कारणेमि परावशरात्मजा
त्वं पराशरात्मजः त्वं धाता त्वं चतुर्णां वेदानां विभागीकर्ता त्वमेव एवं महाप्रज्ञावान् मतिमान् मेधावान् त्वं ब्रह्म अचतुर्वदनो ब्रह्म विबाहुः अपरोहरिः अपालोचनसिंहुः भगवान् त्वम् एतादृशः किं रोदिषि किं चिन्ताक्रान्तोऽसि इति पृष्टः नारदेन व्यासः एवम् उक्तवान् एतादृशी सङ्घटना समजायत कथम् आत्मानमहमुद्धरेयम् एवमपि एवं सर्वं रचित्वा अपि मम सङ्गः जायते इति स्मर्यते मया चिन्त्यते मया कथं सङ्गविस्फोटनं भवति सङ्गविच्युतिः भवति इति प्रश्नः व्यासप्रश्नस्य नारदेन समाधत्तमित्थं भो भगवान् भगवन् भवता बहु कृतं बहु रचितं तथापि कृष्णलीलाः कृष्णगाथाः भक्तिः कृष्णलीलापूर्णं कृष्णलीलासमन्वयं काव्यं किमपि रचनीयं विरच्यम् अस्ति एव एवं श्रीकृष्णमधिकृत्य भगवतः लीलाः अधिकृत्य किमपि दिव्यम् अलौकिकं दिव्यं काव्यं रचयेः इति उक्तं तेन नारदेन तदा भागवतम् आविर्भूतं तदैव आविर्भूतं श्रीमद्भागवतम् एवं व्यासखेदः नारद अनुशासनम् आगमनम् अनुशासनं च ये व्यासनारदसंवादे नारदस्य पूर्वजन्मकथा अपि श्राविता नारदेन अहमपि एवमेव मम पुरा मम पूर्वजन्म एवमभूत् तदा अपि विद्वज्जनानां ब्राह्मणानां श्रोत्रियाणां पादोपसेवनादेव ममापि ये भागवतभक्तिः हरे हरि हरौ श्री श्रीमद्भक्तिः आगता मयि उद्भूता एतदेव कारणं हरिभक्तिरेव कारणं मम एतद्रूपस्य नारदस्य जन्मनि एवमेव कारणमिति तेन उक्तं तथा तदा व्यासेनापि भारतादि बहुग्रन्थकर्त्रा तदा श्रीमद्भागवत रचनाय रचनाय तत्र तत्र सन्नद्धः अभूत् अयम् सन्नद्धीकृतं तेन एवं भगवतो महिमानां महिमा नारदस्य च चरित्रं नारदचरित्रं सर्वम् उक्तं सप्तमे अध्याये द्रौणिदण्डो नाम सप्तमः अध्यायः द्रौणिः अश्वत्थामा अश्वत्थामा बहु पापकारी अयम् आततायी बहु पापं कृतवान् अश्वत्थामा शिशुहन्ता अभूत् रणरङ्गे दुर्योधनः ध्वस्त ऊरुः ध्वस्तोरुः चिन्ताम् उपजगाम दुर्योधनः तं तस्य उपशमनाय एव किमपि अकार्यं कर्तुं सन्नद्धः अभूत् अश्वत्थाम तदा उपपाण्डवान् जघान अयम् उपपाण्डव निद्रासत्तुलसंहरिम्पनकटानी चेतुलेट्लाडिनो भद्राकते भद्राकाराः योद्धुं न आगताः न शस्त्रपाणिनः केवलं सुप्ताः सुप्तानां येषां हनने कथं मनःप्रवृत्तिः भवताम् ईदृशः दुर्मार्गः
ईदृशः काठिन्यं वर्तते भवति इति बहु निन्दापात्रमभूत् अश्वत्थामा. अश्वत्थामानं बध्य अश्वत्थामानं बध्वा अर्जुनः आकर्षन् आगतः. तत्र भीमः हन्तव्यः एव न गुरुपुत्रः इति दाक्षिण्य पात्रं न भवति अयम् एवं हन्तव्यः एव इति भीमेन बहु क्रुद्धे क्रुद्धवता उक्तम्. तथापि धर्म युक्तेन मार्गेण अयम् शासितः विमुच्य रसनाबद्धं बालहत्याहतप्रभः अयं पुरः पूर्वतः एव बालहत्याहतप्रभः. सर्वाः शक्तयः निहताः एव सर्वं तेजः उपहृतमेव बालहत्यादोषात् एवं पुनः हत्या न कर्तव्या पुनः हननं न कर्तव्यम् इत्येव सिद्धान्तीकृतं तत्रत्यैः महात्मभिः धर्मज्ञैः तेजसा मणिनाहीनं शिबिरात् निरयापयत्. मणिं शिरोमुण्डनञ्च मणिं स्वीकृत्य शिरोमण्डनञ्च कृत्वा शिरोमण्डनं कृत्वा मणिं स्वीकृत्य तत्रतः निरयापयत् अयम् एतद् अंशः द्रौणिदण्डः सप्तमे अध्याये एवम् अत्र अष्टमाध्यायः अष्टमः युधिष्ठिर अनुतापः कृष्ण एवम् उपपाण्डवानां हरणानन्तरं धर्मराजस्य युधिष्ठिरस्य अनुतापः वर्तते. नवमे महाद्भुतकथा प्रवर्तते नवमे अध्याये. तत्र भीष्मस्तुतिः धर्मराजस्य राज्यप्राप्तिः अभिवर्णितम् अत्र कथा अभिवर्णिता. भीष्मस्तुतौ अतीव विशेषः वर्तते. त्रिभुवनकमनं तमालवर्णं रविकरगौरवाम्बरं दधानि वपुरलककुलावृताननाब्जं विजयसखे रतिरस्तु मे अनवद्या. इति भीष्मस्तुतिः अतीव विशिष्टा वर्तते. भीष्मस्तोत्रम् अत्यन्तविशिष्टम् अत्यन्त भक्तिस्फोरकम् अत्यन्त आर्द्रं विलसति. तत्र नवमे अध्याये भीष्मः अस्तौत् श्रीकृष्णम् अयं चक्रं न धरामि न धरेयं कदापि इति प्रतिज्ञातवान् श्रीकृष्णः. तथापि प्रतिज्ञाम् उपसंहृत्य स्वीयां प्रतिज्ञाम् अपास्तीकृत्य स्वयं सुदर्शनं चक्रं धृत्वा आगतवान् भीष्मस्य महावीरस्य तस्य मोक्षं प्रदातुमेव तस्मै मोक्षं प्रदातुम् एवं स्वप्रतिज्ञामपि प्रतिज्ञाभङ्गः अपि एवं प्रतिज्ञाभङ्गमपि कृत्वा स्वयं चक्रधारी आजगाम. एवं स्थितौ तत्र भीष्मः अस्तौत् श्रीकृष्णं परमात्मानं स्वामिन् तत्र महाद्भुत ज्ञानविशेषः वर्तते. किमर्थमिति चेत् आगमनसमये सेनयोः उभयोर्मध्ये रथं स्थापय मे अच्युत
इत्युक्तं कृष्णेन इत्युक्तं अर्जुनेन अच्युतः रथमस्थापयत् सेनयोरुभयोर्मध्ये तत्र स्थापयित्वा अयं द्रोणः अयं भीष्मः अयं अश्वत्थामा अयं दुःशासनः अयं दुर्योधनः इति सर्वान् उपलक्षीकरोति सर्वान् परिचयं ददाति अयम् अयमिति एवं बन्धूनां बन्धवे किमर्थं परिचयं ददाति सर्वे अत्यन्तसन्निहिताः बन्धवः एव स्वयं बन्धूनां मध्ये बन्धुवोः मध्ये किमर्थं परिचयः दीयते अनेन कृष्णेन एवं महाभागवतेन भीष्मेन सर्वं ज्ञातं ज्ञातपूर्वमेव एतत् एवं परिचयकरणव्याजात् परिचयकरणव्याजेन आयूंषि अपकर्षति श्रीकृष्णः सर्वेषां शत्रूणाम् आयूंषि अपकर्षति स्वयमेव कथम् अयं दुर्योधनः अयं दुःशासनः अयं भीष्मः इति वचनात् केवलदर्शनेन दृग्भ्याम् आयूंषि अपकर्षति एतद् रहस्यं जानाति भीष्मः एवं तत्र व्याख्यातॄणां महिम्ना तत्र व्यासेन अनुक्तेऽपि मूले व्याख्याने सर्वत्र स्वीकृत्य आन्ध्रभाषायां पोतनमहाकविना एतदुक्तं सर्वम् పరభూపాయువులెల్ల చూపుల శుంభకేళి వంచించు పరభూపానాం పరభూపాలానాం ఆయుంషి దృగ్వ్యాజేన శుంభకేళి వంచించు ఏ సర్వం ఆయుంషి కర్షతి ఆకర్షతి అయం శ్రీకృష్ణః ఇతి ज्ञातपूर्वं सर्वं एवं अस्तौत् श्रीकृष्णं महात्मानं अयं भीष्मः एवं भीष्मस्तुतो अतीव विशेषाः दृग्गोचराः भवन्ति अस्माकं एवं तदनन्तरं श्रीकृष्णस्य द्वारकागमनं श्रीकृष्णस्य द्वारका आगमनसमये तत्र स्त्रीणां सर्वासां तत्र कथं सेवा कृता कथम् आशा वर्तते तासां मनसि इति सर्वमपि तत्र मधुरतया उक्तं तं मेनिरे अवलाः मौढ्यात् स्त्रैणं च अनूरतं रहः अप्रमाणविदो भर्तुरीश्वरं मतयो यथा एते सर्वे एताः सर्वाः स्त्रियः मनसि विचिन्तयन्ति ते ताः सर्वाः किमिति कृष्णं मानुषं रूपं परमशृङ्गारिणं परमसौन्दर्यवन्तं परमं सुन्दरं ते भावयन्ति तत् सत्यमेव परन्तु एतासां यदि ताः भक्तियुक्ताः भवन्ति तदा एव अनुभवयोग्यः कृष्णः न तु अन्यथा केवलं भक्तिमतां भक्तिचेतसामेव अनुभवे आगच्छति कृष्णः नान्यथा अभक्तिमतां केवलं भौतिकदृष्टिमतां न तु तत्साध्यं भवति एवम् अतीव सुन्दरम् उक्तं तत्र सर्गे तदनन्तरं दश एकादश सर्गेषु सर्गयोः एवमेव उक्तं द्वादशे सर्गे द्वादशे अध्याये परीक्षित जननं परीक्षित उत्तरा गर्भे एव तत्र ब्रह्मास्त्रप्रयोगः कृतः
అశ్వత్థామ్నా అశ్వత్థామ్నా ప్రయుక్తః ప్రయుక్తం బ్రహ్మాస్త్రం యత్ తస్య స్వయమపి బ్రహ్మాస్త్రం ప్రయుక్త్వా కృష్ణ ఆదేశేన అర్జునః విశిఖద్వంద్వోపసంహారం కృతవాన్. తదనంతరం తత్ర గర్భే ఏవ మాతృగర్భే ఏవ కుతో భగవాన్ కుతో భగవాన్ ఇతి భగవత్కృతే సర్వతః సర్వత్ర దిక్షు పరితః ఈక్షితవాన్ సః పరీక్షిత్. పరితః ఈక్షతే భగవత్కృతే, భగవాన్ కుత్ర వర్తతే, కుత్ర విద్యతే, కథం తం అనుసరామి, కథం దర్శనం కరోమి ఇతి గర్భే మాతృగర్భే ఏవ తావాన్ మహాభక్తః తావాన్ భాగవతోత్తమః పరీక్షిత్ రాజేంద్రః తదర్థమేవ భాగవతీ కథా లోకే సంభూత అభవత్. తదర్థమేవ భాగవతీ కథా ఆగత. ఏవం ఏతావాన్ పుణ్యాత్మా అయం మహాత్మా అస్య పరీక్షిత్ రాజేంద్రస్య జననం ద్వాదశే అధ్యాయే ఉపవర్ణితః. జననం ఉపవర్ణితం తథా త్రయోదశే అధ్యాయే గాంధారీ ధృతరాష్ట్రయోః వైరాగ్యేన అరణ్య గమనం, ద్వారకాయాం తత్ర చతుర్దశే అధ్యాయే అర్జునస్య ద్వారకాయాః ఆగమనం, చతుర్దశ అధ్యాయే ధర్మజ విదర్కాః కిం కిమభూత్ కాని దుర్నిమిత్తాని అనేకాని దుర్నిమిత్తాని దృశ్యంతే కిమభూత్ శ్రీకృష్ణస్య సర్వే కుశలినః ఇతి బహుధా వితర్కితం ధర్మరాజ్ఞ. ఏవం పరీక్షిత్ పంచదశే పరీక్షిత్ పరీక్షితే రాజ్యదానం, రాజ్యం సమర్ప్య ధర్మరాజాదయః సర్వే గచ్చంతి అరణ్యం గచ్చంతి. శ్రీకృష్ణస్య వైకుంఠగమనమపి ఏవమేవ యస్మిన్ దినే దివం యాతే శ్రీకృష్ణే, కృష్ణః యస్మిన్ దినే దివం యాతే తస్మిన్నేవ దినే తద్గమనా అనంతరం కలిహి ఆగత కలిరాగతః. కలి యుగః ప్రవిష్టః తస్మిన్నేవ దినే. ఏవం కలిహి సంప్రవిష్టః. కలిర్నామ కిం, కలిర్నామ కథం భూతః. కృష్ణస్య గమనం యథా భవతి తదా బహు దుఃఖితః ధర్మరాజః. కిం సంజాతం, బహు దుఃఖితః అర్జునః. అర్జునాయ తత్వం బోధితం తత్ర మహాత్మభిః. కిమర్థమిది చేత్ కంటకం కంటకేనైవ ద్వయం చాపి ఈషితుః సమం. కంటకం తు శరీరం తు కంటకం భవతి. కంటకోద్ధరణాయ జగతి భూభారభూతాః ఏ సంతి కంటకాః తేషాం ఉద్ధర్తే తాన్ ఉద్ధర్తుమేవ అత్ర ఆగతం, అత్ర కృష్ణరూపేణ ఆగతం. అనేన ఏతత్ శరీరాణాం మహాభారత యుద్ధ వ్యాజేన సమ్యక్ ఏతత్ ప్రణాళీ పరికల్పిత. సర్వే భూభారభూతాః పాపాత్మానః ఏ వర్తంతే తేషాం తద్రూపాణాం కంటకానాం ఉద్ధరణం కృతం. తద్రూపాణాం కంటకోద్ధరణ తద్రూప కంటకోద్ధరణ కరణ అనంతరం కిం క్రియతే అనేన స్వయమపి కంటకరూపేణ ఆగతః ఖలు. తస్య శరీరమపి ఏకం కంటకమేవ. ఏతదపి
एतस्यापि उद्धरणं करणीयमस्ति। तदर्थमेव शरीरत्यागः भौतिकशरीरत्यागः कृतः वैकुण्ठगमनमपि कृतम्। अत्रतः स्वक्षेत्रं वैकुण्ठं वैकुण्ठधाम तेन सम्प्राप्तम्। एवं तदनन्तरं यदा मुकुन्दो भगवान् इमां महीं जहौ स्वतन्वा श्रवणीयसत्कथः वैकुण्ठधाम तदा तदाहरेवा अप्रतिबुद्धचेतसाम् अभद्रहेतुः कलिरागतः स्वयम्। अभद्रहेतुः कलिः अन्ववर्तत। एवं कलिः पृथिवी धर्मदेवतयोः संहितसम्भाषणं परीक्षिता महाभागेन सम्भाषणं श्रुतं। किं क्षत्रबन्धून् कलिनोपसृष्टान् राष्ट्राणि वा तैरवरोपितानि इतस्ततो वा असनपानवासः स्नानव्यवायोन्मुखजीवलोकम्। एवं कलेः निग्रहः अपि कृतम् परीक्षिन् महाराज्ञ। त्वां वर्तमानां नरदेव देहेषु अनुप्रवृत्तोऽयम् अधर्मपूगः लोभः अनृतं चौर्यम् अनार्यम् अम्हः ज्येष्ठा च माया कलहश्च दम्भः। एतत् स्वरूपः कलिः अन्ववर्तत कलौ युगे। तपःशौचं दया सत्यम् इति चत्वारि पदानि, परन्तु एकैकस्य युगस्य क्रमेण एकैकस्य लोपः समभूत्। अत्र कलौ अवशिष्टः पायेकः एव पादः वर्तते। एवं तदर् पापस्वरूपः तत्र पापः कलिः पापस्वरूपः कलिः तत्र स्वर्णे द्यूते स्त्रीषु एवं चतुर्षु प्रदेशेषु विद्यमानः स्वस्य प्रतिभां प्रकटीकरोति। अद्यापि एव प्रकटीकरोति एव कलिः। स एव युगः वर्तते खलु। एवं तत्र एकवारं शिरोभूषणं किरीटं धृत्वा मृगया विनोदाय गतवान् परीक्षिन् महाराजः। तत्र गतवान् यदा सः पिपासार्दितः तदा आश्रमं शमीकस्य आश्रमं जगाम। तत्र तपोनिष्ठं शमीकं दृष्ट्वा अयं नटति अयं व्यलीकं तपः नटति इति भ्रान्त्या तत्र मृतं सर्पम् एकं स्वीकृत्य तद्गले उपस्थाप्य पुनः स्वराज्यम् आजगाम। शृङ्गी नाम तत्पुत्रः शमीकपुत्रः शृङ्गी बालः तत्र आह पुत्रे इति अतीव क्रुद्धः तं शशाप। सप्तमे अहनि तक्षक सर्पदष्टः अयं विनश्येत् नश्येदिति। एवं शापं श्रुत्वा यथार्हं मम कृत्यं मम अपकारः अपमानं कृतं महात्मने शमीकाय
मया अपमानं कृतमेव तदर्थं एतत् शापः अनुरूपः इति एव तेन चिन्तितं राज्ञा धर्मात्मना एवं तत्र शृङ्गशापानन्तरं सप्तमे अहनि सप्तसु दिनेषु मध्ये किं करोमि केन कर्मणा अहं विमुक्तो भविष्यामि अहं मोक्षारुहो भविष्यामि इति मत्वा शुकानुग्रहेण सर्वान् ऋषीन् आहूय तत्र चर्चा कृतवान् एवं कृत्वा सारांशत्वेन सारत्वेन भागवतश्रवणादेव सप्ताहं सप्ताहेषु मुक्तिं साधयामि अवश्यं मुक्तिं लभेयम् इति तत्र शुकानुग्रहेण भागवतश्रवणमेव भागवतस्य कथाप्रसारः लोके प्रावर्तत अद्यापि अस्माभिः अस्मिन् कष्टे समये कष्टे काले भागवतश्रवणं भागवतकथनम् इति द्वादशानां स्कन्धानामपि एकैकस्मिन् दिने एकैकस्य एवं प्रणाली अति रमणीया कृता तत्र आयोजकैः इति आयोजकेभ्यः अहम् आशीर्वचनं ददामि कृतज्ञकार्तज्ञमपि विनिवेदयामि अतीव समीचीनमेतत् कर्म अनुष्ठीयते अस्माभिः तपो दीक्षया श्रद्धावान् लभते ज्ञानमिति खलु तत्र तपो दीक्षावद्भिः अस्माभिः सर्वैः एव तत्र अत्र अस्मिन् कार्यक्रमे भागीकृत्य सर्वे वयं श्रीकृष्ण अनुग्रहं भगवतः अनुग्रहम् उपभजामः इति अहं विराम इत्यहम् उक्त्वा विरामसमये मम महाकाव्ये विश्वभारते कृष्णस्य वर्णनं कृतं तत्र एक द्वि श्लोकयोः अहं वर्णनं तत्र गानं ददामि मथुरा मधुरा माधुरमाधराधरा मधुरा माधुरमाधराधरा मधुदामोदरसत्कथाधरा मधुदामोदरसत्कथाधरा बहुलीलावृतमेघमेदुरा बहुलीलावृतमेघमेदुरा यमुनापूरविहारसुन्दरा गोपेति गोपवरदेति गदाधरेति तत्र यमुना चिन्तयन्ती गच्छति चिन्तयन्ती प्रवहति यमुना कथं चिन्तयति चिन्तयन्ती गोपेति गोपवरदेति गदाधरेति गोविन्दगुह्यपदनिग्रहविग्रहेति गोविन्दगुह्यपदनिग्रहविग्रहेति कालियमर्दनः मर्दनं कृतवानयं गोवर्धनोद्धरणचञ्चदुरुक्रमेति गोवर्धनोद्धरणचञ्चदुरुक्रमेति जोघुष्यते यमुन एव तदा चलन्त्या एवं यमुना चिन्तयति कृष्णन् कृष्णेति कष्टहरणेति कृपाधरेति कृष्णेति कष्टहरणेति कृपाधरेति कंसान्तकेति घनकौस्तुभ कंसान्तकेति घनकौस्तुभभूषणेति कालीय मौलिगणदीप्तपदाम्बुजेति
కాళీయమౌళిమణిదీప్తపదాంబుజె కాళిందికా ప్రళపతీవచయాంతి భంగైః స్వతరంగైః ఏవం ఏవం ఏకమేవ శ్రావయిత్వా అహం విరమామి. దృష్ట్వా దృష్ట్వా ముకుందం శ్రద్ధరావృత్తే దృష్ట్వా దృష్ట్వా ముకుందం ప్రతిపదమనిశంస్యామలం కోమలాంగం. దృష్ట్వా దృష్ట్వా ముకుందం ప్రతిపదమనిశంస్యామలం కోమలాంగం. స్పృష్ట్వా స్పృష్ట్వా తదీయం పదయుగకమలం తీరసోపానలంబి. స్పృష్ట్వా స్పృష్ట్వా తదీయం పదకమల యుగం తీరసోపానలంబి. ఆపీయాపీయ నామామృతమథ యమునా కృష్ణ కృష్ణేతి నిత్యం. ఆపీయాపీయ నామామృతమథ యమునా కృష్ణ కృష్ణేతి నిత్యం. శ్యామ శ్యామాభవం భోః ఇతి వదతి యథా తద్వదేవాభియాంతి. ఏవం కృష్ణస్య పరమాత్మనః స్మరణం కృతం. తత్ర యమునా వ్యాజేన మయా కృతం. అద్యాపి స్మర్యతే కృష్ణః పరమాత్మా అస్మాన్ నః అనుగృహ్ణాత్ శ్రీకృష్ణః రుక్మిణీ సత్యభామాభ్యాం సహితః శ్రీకృష్ణః అనుగృహ్ణాత్ అస్మాన్ భారత కథానాయకః సర్వలోకనాయకః సర్వభూతధారీ తథా శ్రీకృష్ణః అస్మాన్ అనుగృహ్ణాత్ ఇతి శం. స్వస్తి ప్రజాభ్యః. కథం వా కేన వా వచసా అహం కార్తజ్ఞం నివేదయామి ఇది తు నజ్ఞాయతే. యతః శ్రీమద్భాగవత ప్రథమస్కందస్య సారాంశః ఏకస్యాం హోరాయాం కథనీయం ఇతి తు అస్మాభిః సమయోపి దత్తః. విద్వద్భిః సమయః నిశ్చయేన అనుష్ఠీయతే పరిపాల్యతే చ. ఈ మమ తు ఏతత్ కుతూహలమాసీత్ ఏకస్యాం హోరాయాం ఏకస్య స్కందస్య సారాంశః కథం వా నిరూపయితుం శక్యతే ఇతి. కింతు యం కంచన అపి ప్రధానం అంశం అవిహాయ సర్వమపి అంశం స్పృష్ట్వా యథావా భీష్మస్తుతిః తత్ర శ్రీకృష్ణస్య కరుణ స్వశిష్యాయ స్వప్రతిజ్ఞామపి స్వయం సహ పరిహరతి త్యజతి ఇతి స్వనిగమం అపహాయ మత్ప్రతిజ్ఞాం మృతమధికర్తు ఉపప్లుతూ రతస్థః ఇతి యథా భాగవతే ఉక్తం తత్సర్వం నారదస్య ప్రార్థనా వా భవతు. ఏతదారభ్య పరీక్షిత్ శాప ప్రదాన పర్యంతం యః సమగ్రః తథా సారాంశః యః కశ్చనాపి అంశః సః అవిహాయ భవద్భిః సమ్యక్ నిరూపితః. అస్మాభిస్తు సామాన్య మనుష్యైః భవాదృశానాం విద్వత్తల్లజానాం కృతే కిం వా అర్పయితుం శక్యతే. భూయిష్ఠాంతే నమవుక్తిం విధేమ ఇతి ఉపనిషద్వాక్యం కేవలం వయం స్మరామః తావదేవ. పునః పునః అస్మాకం సంస్థానేన ఏతాదృశేషు కార్యక్రమేషు భవతాం ఉపస్థిత్య సంస్థానం ఇమం భవంతః సార్థకీకురువంతు పవిత్రీకురువంతు ఇతి పునః అహం సంప్రార్థయే. భూరిషః భూరిషః నమస్సుమాంజలిం. పునః ఇదానీం అహం అగ్రే సరామి. అగ్రే వ్యాఖ్యాత అస్తి ప్రొఫెసర్ మధుసూదన పిన్నా మహోదయ. అహం ఏకం విషయం విస్మృతవాన్. తత్ర అస్మాభిః మాడుగల నాగఫణి శర్మ మహోదయస్య సవిధే ప్రార్థనా కృత్వా శ్రీమద్భాగవతస్య వ్యాఖ్యానం కరోతు ఇతి.
సహ అస్మాకం కృతే ఆఫర్ అపి దత్తవాన్ పూతన భాగవతమపి శ్రావితవాన్. ఏవం ఆత్మానం ధన్యం మన్యామహే ఏతేన. అపిచ అత్ర విరాజతే పునః విద్వాన్ మధుసూదన్ పెన్నా మహోదయ, అయంచ కవికులగురు కాళిదాస సంస్కృత విశ్వవిద్యాలయే దర్శన సంకాయ ప్రముఖ అస్తి, రాష్ట్రీయ సంస్కృత విశ్వవిద్యాలయ తిరుపతి, ఏనం విద్యా వాచస్పతి పదవీ ప్రదానేన సభాజయామాస, సాహిత్య అకాదమీ ప్రశస్తే భాజనమపి అయం మహోదయ అస్తి, ఆహత్య పంచ త్రింశత్ గ్రంథానాం రచయిత ఆవిష్కర్త అయమస్తి, న కేవలం భారతే నెదర్లాండ్ ఇత్యాది దేశేషు సంచారం కృత్వా భారతీయ దర్శనానాం భారతీయ సంస్కృతే ప్రచారం అయం మహోదయ కరోతి. ఏతత్ సర్వమపి విహాయ విపశ్చిద అపశ్చిమ అయం అతీవ సజ్జన వినయశీల ఇది సర్వేషామపి విదుషాం ఆదర్శప్రాయ ఇది అహం చింతయామి. అద్య ఆంధ్రదేశ జాతయో ద్వయో విపశ్చిద అపశ్చిమయో దర్శనం అస్మాభిః కృతం ఇది వయం ధన్యాః. యతః తత్ర అప్పయ్య దీక్షిత మహోదయ స్వయం తమిళు ప్రదేశే జాతః, తథాపి సహ కథయతి ఆంధ్రత్వం ఆంధ్రభాషా చ ప్రభాకర పరిశ్రమః తత్రాపి యాజుషీ శాఖ నాల్పస్య తపసఫలం ఇది, తపసఫలం భవాదృశాః విద్వాంసః తాదృశానాం విదుషాం దర్శనమేవ అస్మాకం భాగదేయం మన్యామహే. తత్ర విపశ్చిదపశ్చిమస్య ప్రొఫెసర్ మధుసూదన పెన్నా మహోదయస్య చరణ నలినయోః సాష్టాంగ ప్రణతితతీః సమర్ప్య అహం ప్రార్థయే. శ్రీధరీయం వ్యాఖ్యానం తస్య విమర్శం భవంతః కుర్వంతు. ధన్యోస్మి మహాభాగాః. ఓం ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజినీవతి ధీనామవిత్ర్యవతు అస్మద్గురుభ్యో నమః. కస్మై కేన విభాసితోయమతులో జ్ఞానప్రదీపః పురా తద్రూపేణ చ నారదాయ మునయే కృష్ణాయ తద్రూపిణ యోగీంద్రాయ తదాత్మనాద భగవద్రాతాయ కారుణ్యతః తచ్చుద్ధం విమలం విశోకమమృతం సత్యం పరం ధీమహి. యస్యావతార కార్యాణి గాయంతి అస్మదాదయః నయం విదంతి తత్వేన తస్మై భగవతే నమః. ఓం నమో భగవతే వాసుదేవాయ. అస్మద్గురుభ్యో నమః. యథా మయా క్వచిద్ ఉక్తం, చంద్రమాః నిష్ప్రభః సాక్షాత్ పురస్తాత్ చండదీధితేః వరాకస్తత్ర ఖద్యోతః తేజోగర్వం కథం వహేత్ ఇతి. తర్హి చండదీధితేః పురతః కస్యచిత్ ఖద్యోతస్య తేజః యాదృశం భవతి తథా మమ స్థితిర్భవత్యత్ర. యతః మమ ఏకయా దృష్ట్యా గురుకల్పాః శ్లోకరచనాయా తే అత్యంతం ఆదరభాజనం అస్మాకం నాగభణిశర్మాణః, తథా అపరే చ గురవః అత్ర విరాజంతే అస్మాసు మహామహోపాధ్యాయాః రంగరామానుజాచార్యస్వామినః. ఏతాదృశేషు మహాపురుషేషు అత్ర విరాజమానేషు సత్సు కశ్చిద్ మాదృశః మందమతిః కథం వా ఆత్మనః వాణీం వ్యాపారయేత్ ఇతి. పరంతు భగవతః కృప అన్యాదృశీ విద్యతే, అతః కస్య ముఖాత్ కిం వాచేయేత్ ఇత్యత్ర భగవానేవ పరమః ప్రమాణమితి మత్వా అహం యథాశక్తి శ్రీధరీయ వ్యాఖ్యాయాః స్వరూప ప్రాశస్త్యాది విషయే కించిత్ వక్తుమిచ్ఛామి. తత్ర యదా వయం పశ్యామః భాగవతస్య స్వరూపం కీదృశం ఇత్యుక్తే తత్ర స్పష్టం దృశ్యతే పరీక్షిన్ మహారాజస్య మరణాసన్నత,
ततः भागवतस्य आरम्भः। पुनः अन्ते तस्य मोक्षः इति, अतः मरणात् मोक्षं प्रति गतिः। परन्तु कुतः मरणान् मोक्षं प्रति गतिः कथं भवति? वयं सर्वेपि मरणाद्भीताः, वयं सर्वेपि मरणं परिजिहीर्षामः। अस्तु, तथापि भौतिकदेहस्य मृत्युः निश्चितः, सः न परिह्रियते। परन्तु मरणभावना गच्छति, अतः मरणं कस्य इति प्रश्नस्य उत्तरं यदि प्राप्तव्यं तर्हि भागवतं पठनीयम्। यतः भगवत्तत्त्वं यदि सम्यक्तया ज्ञातं सुष्ठु हृदये स्थापितं, यथा आरम्भे एव कथ्यते सद्यो हृदि अवरुध्यते इति यदुक्तं, तदेव मनसि निधाय भाति यत् ये केचन मुमुक्षवः स्युः तैः अवश्यमेव भागवतं। सर्वेपि कथयन्ति भवतां स्वरः न्यूनः अस्ति इति, हेड्फोन्तः वा? हेड्फोन् कारणेन किं न जानामि, हेड्फोन् किञ्चित् समीपे करोतु तर्हि स्वरः सम्यक् आगच्छति। एवमेवं, धन्यवादाः। इदानीम् अहं किञ्चित् भाषित्वा पश्यामि कथं श्रूयते इति भवन्तः सूचयन्तु। इदानीं कथं श्रूयते? समानमेव, समानमेव। इदानीं मया हेड्फोन् परित्यक्तं। सम्यक् इदानीं सम्यक् श्रूयते, क्षम्यतां, तत्र कश्चन व्यत्यासः जातः। चिन्ता नास्ति। तर्हि अत्र मयि आदरात् अर्थेष्वभिज्ञस्वराट् तेने ब्रह्म मुदा य आदिकवये मुह्यन्ति यत् सूरयः इत्यादि आरभ्य प्रथमे अध्याये एकेचन षट् प्रश्नाः कृताः। प्रथमं तावत् पुंसाम् एकान्ततः श्रेयः किम् इति, अर्थात् पुंसाम् आत्यन्तिकं श्रेयः किम् अस्ति, अवतारप्रयोजनं किम्, लीलाः अर्थात् अवतारकार्याणि कानि, अवतारकथाः काः, पुनः कृष्णावतारचरितं किम्, पुनः कृष्ण अवतारपरिसमाप्तौ धर्मः कं शरणं गतः इति षट् प्रश्नाः तत्र तथा दृश्यन्ते। तेषु चतुर्णां प्रश्नानाम् उत्तरं तावत् द्वितीयाध्याये एव लभ्यते। तथा एवं भागवतस्य आरम्भः तदनन्तरं विकासश्च दृश्यते। वयं श्रीधरस्वामिनां व्याख्यानस्य माहात्म्यं किमिति अग्रे द्रक्ष्यामः अवश्यम्। परन्तु तत्पूर्वं यस्य महतो ग्रन्थस्य व्याख्यानं श्रीधरस्वामिभिः विहितं, तादृशस्य ग्रन्थस्य माहात्म्यम् अस्माभिरपि ज्ञातव्यं। ततोपि अत्र विशिष्य किं प्रयोजनम् अनुलक्ष्य एतस्य ग्रन्थस्य आविर्भावो जातः, महापुराणं खलु, एतस्य आविर्भावो जातः इत्यपि अस्माभिः द्रष्टव्यम्। शास्त्रसारः वीर्यं कर्म पालनम् इति चत्वारि उत्तराणि, अर्थात् वस्तुतः षट् प्रश्नाः कृताः, षट्सु चतुर्णां प्रश्नानाम् उत्तराणि द्वितीयाध्याये एव दृश्यन्ते। पुनः एतस्य स्वरूपम् अग्रे चतुर्थे स्कन्धे दशमाध्याये आरम्भे एव कथं निरूपितमित्युक्ते, अत्र सर्गो विसर्गश्च इति प्रथमश्लोकः, अत्र सर्गो विसर्गश्च स्थानं पोषणम् ऊतयः इति दर्शिते, तथा तत्सर्वमपि दर्शयित्वा दशमस्य विशुद्ध्यर्थं नवानामिह लक्षणम् इत्यपि कथितम्। तर्हि वयमेवं पश्यामः यत् भगवतः स्वरूपस्वभावादिगुणादिवर्णनं, अवतारप्रयोजनम्, अवतारस्वभावः, अवतारमहात्म्यम् इत्यादि निरूपणं, ततः भागवतनिरूपणमित्यपि वैशिष्ट्यमस्य, यतः भागवतान् विना भगवतः स्वयं स्थितिः कुत्र, अतः भागवताः परमोत्तमाः भवन्ति, तथा भागवतनिरूपणमपि अत्र, भागवतधर्माश्च कथिताः इति एतत् सर्वं दृश्यते। तत्र दशमस्य विशुद्ध्यर्थमिति आश्रयः कः इत्युक्ते, तत्र स्पष्टं कथितम्, आभासश्च निरोधश्च यतस्तु अध्यवसीयते स आश्रयः कः, परं ब्रह्म परमात्मेति शब्द्यते इति। अतः
यः आश्रयः आभास निरोधादि आश्रयरूपेण प्रतीयते सः आश्रयः किं शब्दः किं वचाः किं रूपः इत्युक्ते स आश्रयः परब्रह्म परमात्मा. वस्तुतः उपनिषत्सु अन्यत्रापि परब्रह्म परमात्मा इत्यादि स्वरूपं बोध्यते, परन्तु तदपेक्षया तस्य स्पष्टनिरूपणम् अर्थात् सपरिकरनिरूपणम् अत्रैव दृश्यते भागवते. अतः स आश्रयः इत्युक्त्वा अस्माकं लक्ष्यं तत्र आहृतम्. अस्माकं लक्ष्यम् इत्युक्ते ये भगवत्प्रधानाः भवन्ति ये न भवन्ति, उभयविधाः तत्र लक्ष्यभूताः. कथम् इत्युक्ते तत्र वस्तुतः ईश्वरः कः इति प्रथमं बोद्धव्यम्. तदनन्तरं तत्र रुचिर्जायते, अतः भक्तिः सहजा, सहजस्थितिः भक्तिरिति उदेत्येव. परन्तु ईश्वरः कः इति कथं ज्ञायेत इत्युक्ते तदर्थमेव भिचारिणी भक्तिः भवति. सा भक्तिः इतोपि वर्धमान साध्यभक्तिपर्यन्तं ज्ञानोत्तरभक्तिपर्यन्तं गमिष्यति इति. ये ईश्वरे विश्वासं न कुर्वन्ति तैरपि भागवतं पठनीयं. किमर्थं? ते तु ईश्वरे न विश्वसन्ति, अत एव पठनीयं. यतः भागवतपठनोत्तरम् अवश्यमेव तेषां मनसि ईश्वरं प्रति विश्वासः जागृतो भवति. यतः ये न विश्वसन्ति ते भागवतं पठन्ति चेत् वस्तुतः यादृशः ईश्वरः अथवा यादृशस्य ईश्वरस्य यादृशं स्वरूपं विवक्षितं तत् कथं वा भागवते बोध्यते इति ज्ञात्वा ते अवश्यमेव आस्तिका भवन्ति. अतः नास्तिकान् आस्तिकपदे आनेतुम्, आस्तिकानामपि ततोपि दृढतरान् आस्तिकान् कर्तुम् इदम् एकं भागवतम् आविर्भूतम् अस्माकं भाग्यवशात् विशिष्य भारते देशे इति अहं पश्यामि. अतः तत्र स्थानं पोषणं, स्थानमिति वैकुण्ठं धाम, पोषणं पुष्टिः भक्तिः ऊतयः वासनाः इति एतादिकं एतादृशं सर्वमपि समाकलय्य खलु अस्माकं भागवते द्वादशस्कन्धेषु अष्टोत्तरसहस्रश्लोकेषु एतत् सर्वं खलु निक्षिप्तम्. अतः अस्माकं भागवतस्य सारः महापुराणलक्षणरूपेण तत्रैव प्रदत्तः. तद्दृष्ट्वा अस्माकं अग्रे गतिर्भवति भागवतग्रन्थस्य अध्ययने. एवं सर्गो विसर्गश्च स्थानं पोषणमूतयः मन्वन्तर ईशानुकथाः एवं निरोधः इत्यादि एवं दर्शितं तत्र. अर्थात् आश्रयपर्यन्तं मुक्तिः आश्रयः इति. तर्हि मुक्तिः मुक्तिर्हित्वा अनिधा भावं स्वरूपेण व्यवस्थितिः इति तत्रैव बोध्यते. तर्हि स्वरूपेण अवस्थितिः तदर्थम् आवश्यक स्वरूप अवबोधः. कस्य स्वरूपम् अवगन्तव्यं? मत्स्वरूपम् उत मदुपेयस्वरूपम्? अर्थात् वस्तुतः जीवस्य प्राप्यः यः वर्तते भगवान् तस्य स्वरूपम् इति उभयमपि अत्र दर्शितम्. अतः अत्र मार्गः दर्शितः, अत्र उपेता कः इति दर्शितम्, उपेयः कः इति दर्शितम्. तर्हि एतत् सर्वं सम्यक् अवगन्तुं सर्वेषां दर्शनानां शास्त्राणां सारम् आकलयितुं भागवतमिति कश्चन महान् ग्रन्थः, आदरग्रन्थः इति अहं पश्यामि. अतः अवश्यमेव सर्वैः भागवतग्रन्थस्य पठनं कर्तव्यं. तत्र विशिष्य अत्र संस्थाद्वयेन यादृशेन महता उत्साहेन इयं कार्यशाला आयोजिता, तत्र सर्वथापि ते अस्माकं धन्यवादान् अभिवादांश्च अर्हन्ति. यतः एतादृश्या कार्यशालया बहूनां जीवने महत्परिवर्तनं जायते इति मम महान् विश्वासः. यतः ये केचन ऐदङ्कालिकाः भवन्ति तेषां मनस्सु भक्ति
रसोद्रेकः न भवति चेदपि भक्तेः आविर्भावः भक्तेः अङ्कुरः भवति चेदपि ते तत्र भूताः धन्याः भवन्ति. अतः अहं पश्यामि अनया रीत्या भागवतस्य अध्ययनम् अस्माकं सर्वेषां कृते अत्यन्तम् आवश्यकं. यदि वयं पूर्वमेव भक्ताः इतोपि अस्माकं भक्तिः वर्धेत, यदि वयम् अभक्ताः तत्र अवश्यमेव भक्तिरुदीयात्. अनया रीत्या वयं पश्यामः. तत्र एकत्र एवमुच्यते परीक्षिन् महाराजस्य वचनानि एवं सन्ति, यत्र शुकमहर्षिः वदति भगवदाश्रित आश्रित अनुभावः इति. भगवदाश्रितः भरतः, तदाश्रितः राहुगणः, तर्हि तस्य अनुभावः कीदृशः इति यत्र वर्णनं क्रियते तत्र एकं वाक्यं वयं पश्यामः. तद्द्वारा वयम् अवगन्तुं शक्नुमः भागवतस्य भाषा कीदृशी. समाधिभाषा इति वदन्ति, तादृशी भाषा भवति. योह वा इह बहुविधा महाभागवत त्वया अभिहितः पारोक्षेण वचसा इति एकं तत्र वर्तते. पारोक्षेण वचसा महाभागवत बहुविधा त्वया अभिहितः. किं कः अभिहितः? भवलोक भवाध्वा. तत्र पाठान्तरमपि दृश्यते भावाध्वा इत्यपि. तर्हि जीवलोक भवाध्वा अथवा जीवलोक भावाध्वा अयं प्रदर्शितः इति वदति. परन्तु यः कश्चन जीवानां कृते कश्चन अध्वा प्रदर्शितः भागवतग्रन्थे, सः पारोक्षेण वचसा प्रदर्शितः इति. पारोक्षेण वचसा इदं वाक्यं द्विः दृश्यते महापुराणे, अन्यत्रापि दृश्यते, यत् एषा भाषा एतादृशी अत एव विदुषां भागवते परीक्षा इति. कथं? स हि आर्यमनीषया कल्पितविषयः. सः अर्थात् जीवलोकभवाध्वा इति यः प्रदर्शितः सः आर्यमनीषया कल्पितविषयः. तर्हि अव्युत्पन्नलोकसमधिगमः न अञ्जसा इत्यपि तत्रैव दर्श्यते. अर्थात् ये केचन पूतचरिताः भवन्ति, पुण्यश्लोकाः भवन्ति, अत्यन्तमपि सुसंस्कृतशान्तमनसः भवन्ति, ते तावत् भागवतस्य रसग्रहणं कर्तुं शक्नुवन्ति इति. अत एव यथा वयं पश्यामः अन्यत्र, तथा ये केचन अशान्तमनसः, प्रज्ञानेन एनम् आप्नुयात् नैनम् आप्नुयात् इति अन्वयः. तर्हि यथा अशान्तमनसः, यथा अनाचारे केचन रताः भवन्ति, तादृशाः भागवतस्य रसं ग्रहीतुं न पारयन्ति इति. अतः भागवतस्य रसग्रहणस्य कृतेपि कश्चन अधिकारः अपेक्षते. यतः भागवतस्य यत् प्रयोजनम्, अर्थात् जीवलोक भवा अध्वा कश्चन प्रदर्शितः खलु, स च आर्यमनीषया कल्पितविषयः. अतः आर्याणां सुसंस्कृतप्रज्ञया यः कश्चन पन्थाः प्रदर्शितः, सः कथं वा अव्युत्पन्नलोकेन समधिगम्येत इति तत्र वदति. अत एव पारोक्षेण वचसा इति. यतः तत्र बहवः संवादास्सन्ति, बह्व्यः कथास्सन्ति. तत्र विशिष्य कुत्रचित् साधारणप्रज्ञया अवगन्तुम् अशक्याः केचन श्लोकाः सन्ति. अतः सर्वथापि अस्माकं काचन योग्यता अपेक्षते भागवतग्रन्थस्य रहस्यार्थ आकलने. अत एव श्रीधरस्वामिसदृशाः विद्वत् अपश्चिमाः, ते महत्या समाधिप्रज्ञया एतादृशं भागवतरहस्यार्थं विज्ञाय ते व्याख्यानमाध्यमेन अस्माकं पुरतः आविरकार्षुः. अत एव वयं पश्यामः श्रीधराचार्यस्वामिनां कृपा फलमिव एतद् व्याख्यानमत्र उपलभ्यते. सत्यमेव वच्मि यत् श्रीधरीय व्याख्यानपठनमाध्यमेन वयं भागवतरहस्यार्थमपि अवगन्तुं प्रभवामः. यतः तत्र कोशोऽपि दर्श्यते, श्रुतिस्मृतिवाक्यानि प्रदर्श्यन्ते, ब्रह्मसूत्राणि क्वचिद् उद्ध्रियन्ते, तथा क्वचित् लोकन्यायः प्रदर्श्यते, क्वचित् मीमांसान्यायः प्रदर्श्यते. अनया रीत्या व्याख्यानं सरलमपि गूढार्थं, गूढार्थमपि
ప్రసన్నం, ప్రసన్నమపి గంభీరం, గంభీరమపి సర్వ జన హృదయ మనోహరం. ఏతాదృశం ఏకం వ్యాఖ్యానం తాదృశ విద్వత్ అపశ్చిమై వ్యరచి ఇది అస్మాకం మహాన్ ఆనందో భవతి. తత్ర వయం పశ్యామః యదా కలికాలః దృష్టః తదా పరీక్షన్ మహారాజేన పృష్టః ఇదానీం కలికాలః కుత్ర గచ్చేదితి. తర్హి అభ్యర్థితః తదా తస్మై స్థానాని కలయే దదు ఇతి ఖలు ఏకః శ్లోకః శ్రూయతే. తత్ర అభ్యర్థితః తస్మై కలయే కానిచి స్థానాని ప్రదదు, కాని స్థానాని ద్యూతం పానం స్త్రియః సూనాః యత్ర అధర్మః చతుర్విధః ఇతి దృశ్యతే. అతః ద్యూతం పానం స్త్రియః సూనాః ఇతి ఏతాని చత్వారి కలి స్థానాని. ఏతాని యత్ర వర్తంతే తత్ర కలి అవశ్యం వర్తతే. కలిహి కల్కః ఇతి కలహః అధర్మః ఇతి. తత్ర ప్రథమం తావత్ ద్యూతం క్రీడా, తదనంతరం పానం ఆధునికే కాలే దరీదృశ్యతే పానం. తథా స్త్రియః యతః స్త్రీకృత కలహాః క్వచిత్ దేశానపి నాశయంతి ఇతి వయం పశ్యామః. తథా సూనాః అర్థాత్ ప్రాణివధః ఇతి. అత్ర విశిష్య కరోనా కాలే వయం పశ్యామః అధర్మస్థానం సూనాః ఇతి అర్థాత్ సూనరూపేణ యద్ దర్శితం తద్ వస్తుతః కరోనా ఆవిర్భావస్య మూలమేవ. యతః యతః కరోనా ఆవిర్భావో జాత ఇతి శ్రూయతే తత్ర సర్వేషాం ప్రాణినాం వధః కృతః ఖలు. తర్హి తస్య పాపఫలం కుత్ర గచ్చేత్. ఏతద్ రూపేణ సర్వత్రాపి జగతి ప్రసరేత్. తత్ర పాపినః నిష్పాపినశ్చ పీడయేత్. అతః ఏతాదృశః కలికాలః తథా అధర్మస్థానాని కలిస్థానాని ఏవం సర్వత్ర దృశ్యంతే చేత్ కథం వా సాత్వికాః సాత్వతాః శాంతమనసాః కథం వా భవేయుః ఇతి. ఏవం భాతి మనసి. భాగవతే వస్తుతః కిం విజిజ్ఞాస్యం యతః సర్వస్యాపి శాస్త్ర విశేషస్య కించిత్ ప్రయోజనం భవతి. ఆరంభేవ తత్ర అనుబంధ చతుష్టయే అధికారి విషయః సంబంధః ప్రయోజనమితి దర్శ్యతే. తర్హి భాగవతస్య కథం ఏతత్ చతుష్టయం జ్ఞాతుం శక్యేత. తత్ర పశ్యంతు యది ప్రయోజనం న విద్యతే, న విద్యతే ఇత్యత్ర న భవేత్ అథవా న జ్ఞాయేత. ఉభయధాపి అస్మాకం తత్ర మనఃప్రవృత్తిర్న భవతి. అతః సర్వథాపి ప్రయోజనం ఇతి పురతో నిధాయ వయం ప్రవర్తామహే. యమర్థం అధికృత్య పురుషః ప్రవర్తతే తత్ఖలు ప్రయోజనం. అతః భాగవతస్య ప్రయోజనం కిం ఇత్యుక్తే తత్రైవ ద్వితీయే స్కంధే స్పష్టం అభిహితం. ఏతావదేవ జిజ్ఞాస్యం, ఏతావదేవ జిజ్ఞాస్యం తత్వ జిజ్ఞాసున ఆత్మనః అన్వయ వ్యతిరేకాభ్యాం యత్ స్యాత్ సర్వత్ర సర్వదా ఇతి. ఏతస్యైవ ఏకం ప్రతిఫలనం, ప్రతిబింబనం వయం ప్రథమే శ్లోకే పశ్యామః. జన్మాద్యస్య యతః అన్వయాత్ ఇతరతశ్చ ఇతి. ఏతద్వయమస్తి, అన్వయాత్ ఇతరతశ్చ. తదేవ స్వీకృత్య భాగవత ప్రయోజన రూపేణ అన్యత్రాప్యభిహితం ద్వితీయే స్కంధే ఏతావదేవ జిజ్ఞాస్యం తత్వ జిజ్ఞాసునా ఆత్మనః. పశ్యంతు తత్వం ఇతి వస్తునః స్వరూపం. తత్వమితి సతశ్చ సద్భావః అసతశ్చ అసద్భావః ఇతి న్యాయభాష్యేపి కథ్యతే. అతః తాదృశం ఖలు వస్తు తత్వం. తర్హి తత్వం జిజ్ఞాసతే కశ్చన. తత్వం జిజ్ఞాసమానాయ కిం ఉపాయరూపేణ ప్రదర్శితం ఇత్యుక్తే తత్వ జిజ్ఞాసునా ఆత్మనః ఏతావదేవ జిజ్ఞాస్యం ఇతి జిజ్ఞాసా విషయరూపేణ కించిత్ తత్ర ప్రదర్శితం. కిం తత్, తత్ర అస్మాకం బుద్ధిః ప్రసరతు. కిం తదిత్యుక్తే అన్వయ వ్యతిరేకాభ్యాం యత్ స్యాత్ సర్వత్ర సర్వదా ఇతి. దేశకాలానురోధి కించన తత్వం విద్యతే తన్నిత్యం తత్ తత్రాపి దర్శితం. సత్యం పరం ధీమహి ఇతి ప్రథమ శ్లోకే. తథా ద్వాదశాధ్యాయస్య అంతిమ ద్వాదశ స్కంధస్య అంతిమాధ్యాయస్య శ్లోకేపి సత్యం పరం ధీమహి ఇత్యుక్త్వా తత్ యత్కించిన తత్వం విద్యతే తత్ సత్యం. అర్థత్ త్రికాల అబాధితం యత్ స్వసత్తాం నవ్యభిచరతి తత్ సత్యం
इति यथा व्याख्यायते तथा तर्हि तादृशम् एकं तत्त्वमस्ति तत् तत्त्वम् अन्वयव्यतिरेकाभ्यां सर्वदा सर्वत्र भवति यत् स्यात् इत्युक्तं तर्हि अन्वयव्यतिरेकौ कुत्र दर्शनीयौ कुत्र दर्शनीयौ इति प्रथमे श्लोके जन्माद्यस्य यतोऽन्वयात् इत्युक्तं खलु इतरतश्च इत्युक्तम् अतः अन्वयव्यतिरेकयोः स्थलमपि दर्शितम् अस्य इति अचिन्त्यरचनारूपस्य एतस्य जगतः किं जन्माद्यस्य यतः इति एतद् द्वितीयं सूत्रं ब्रह्मसूत्रस्य तदपि दर्शितम् अस्य जन्म आदि अर्थात् जन्मस्थितिभङ्गाः इति जन्मस्थितिभङ्गाः अस्य जगतः यतः इति करणनिर्देशः तत् ब्रह्म इति वाक्यशेषः तर्हि यतः अस्य जगतः जन्मस्थितिभङ्गाः भवन्ति तत् कारणं ब्रह्म तत् कीदृशं कारणमित्यत्र विप्रतिपत्तिर्भवति यथा अन्यत्र दृश्यते तद् उभयविधमिति केचन स्वीकुर्वन्ति एकविधमिति अपरे स्वीकुर्वन्ति तर्हि स्वस्वसम्प्रदायानुसारं कारणस्वरूपे विप्रतिपत्तिरस्ति परन्तु धर्मविषये विप्रतिपत्तिर्नास्ति यतः तादृशशक्तिमतः भगवतः विषये विप्रतिपत्तिर्नास्ति सर्वे अभ्युपगच्छन्ति यत् किञ्चन तत्त्वमस्ति तद् भगवत्तत्वं तत् सर्वज्ञं सर्वशक्तिवत् सर्वव्यापी इति तर्हि तत्तत्त्वम् अन्वयव्यतिरेकाभ्यां यत् स्यात् तत् जिज्ञास्यम् इति अन्वयः तर्हि अन्वयव्यतिरेकाभ्याम् इत्यत्र यत्सत्त्वे यत्सत्त्वमिति अन्वयः यदभावे तदभावः इति व्यतिरेकः तर्हि यत् सत्त्वे सर्वमिदं सत् इति भवति एतत् असत् भवति चेदपि यत् सर्वदा तिष्ठति तदेकं तत्त्वं ब्रह्म परमात्मा इति अत एव जन्माद्यस्य यतः अन्वयात् इतरतश्च इति तत्र दर्शयित्वा पुनः द्वितीये स्कन्धे नवमे अध्याये पुनश्च दर्शितम् अन्वयव्यतिरेकाभ्यां यत् स्यात् इति तत्र दर्शितं सर्वत्र सर्वदा इति तर्हि एतद् भागवतप्रयोजनम् यत् एतस्य जगतः अन्वयव्यतिरेकाभ्यां यत्र स्थितिः तत्तत्त्वं परमात्मतत्त्वं भगवत्तत्त्वं तदेव भागवतस्य परमप्रयोजनम् इति एकम् अपरं तावत् द्वितीयाध्यायस्य आरम्भे एव उच्यते एतावान् साङ्ख्ययोगाभ्यां स्वधर्मपरिनिष्ठया जन्मलाभः परः पुंसाम् एतावत्पर्यन्तं शृण्वन्तु किं वदति साङ्ख्ययोगाभ्यां साङ्ख्यम् इति ज्ञानं योगः इति अनुष्ठानम् इति रीत्या वयं दृष्ट्वा साङ्ख्यं योगः इति शास्त्रद्वयेनापि साङ्ख्ययोगाभ्यां स्वधर्मपरिनिष्ठया जन्मलाभः कः परः जन्मलाभः अर्थात् परमपुरुषार्थसिद्धिः कथम् इत्युक्ते अन्ते नारायणस्मृतिः इति तत्र श्लोके वर्तते अतः सर्वेषां परमपुरुषार्थः कः इत्युक्ते अन्ते नारायणस्मृतिः तर्हि नारायणः कः इति जिज्ञासा तु सहज तन्नारायणस्वरूपं तदवतारवैभवं तत्रापि विशिष्य पूर्णावतारस्य श्रीकृष्णपरमात्मनः वैभवं तत्सर्वमेव बोधयितुं भागवतम् अतः नारायणस्मृतिः सर्वदा भवेत् अन्तकाले विशिष्य भवेत् येन अस्माकं निःश्रेयसं भवेदिति ये केचन अभिलषन्ति तेषां कृते भागवतम् इति परमामृतं पिबत भागवतं रसम् आलयम् इत्युक्तं लयपर्यन्तम् एतद् भागवतामृतं पिबत इति एतदर्थमेव कथितम् अतः अस्माभिः तादृशस्य भगवत्तत्वस्य रसपानार्थं भागवतं पठनीयम् किमर्थं रसपानं कर्तव्यं यतः अन्यथा तावत् अस्माकं जीवनं नीरसम् रहितं सर्वं लौकिकविषयेषु लग्नाः तत्र परमार्थे विरज्यन्तः लौकिके अर्थे तु अतीवरक्ताः वयं जीवनं यापयामः तर्हि तादृशमनुष्याणां कृते नीरसे जीवने रसं प्राप्तुम् अवसरः कुत्र इत्युक्ते भागवते
अतः इतः रसाभावः अत्रैव रसः रसो वै सः रसं हेवायं लब्ध्वा आनन्दी भवति इति तैत्तिरीय उपनिषदि कथनानुसारं रसः वै सः सः कः अन्वयव्यतिरेकाभ्यां यः सर्वत्र सर्वदा स्यात् स एव रसः अनन्तरं तस्य लीला द्विविधा इति द्वादशस्कन्धे कुत्रचित् श्रूयते तत्र लौकिकी पारमार्थिकी लीला भवति अरे पारमार्थिकी लीला तावद् वैकुण्ठे वयं कीदृशीं लीलां ज्ञातुं शक्नुमः यतः पारमार्थिकीं लीलाम् अवगन्तुं वयं न प्रभवामः तत्र तु परमर्षयः परमसूरयः यथा आळ्वार् गुरवः ते प्रमाणम् अस्मादृशाः न प्रमाणं यतः वयं पारमार्थिकीं लीलाम् अवगन्तुं न शक्नुमः पश्यन्ति सूरयः दिवीव चक्षुरातम् इति खलु तत्र वेदसूक्ते कथ्यते अतः ते प्रमाणं परन्तु लौकिकलीलाम् अवगम्य तत्र रसम् अनुभवितुम् अस्ति शक्यता तदनुभावमेव भक्तविर्भाव अतः व्यासमहर्षिः महता प्रेम्णा महता कारुण्येन अस्माकं सर्वेषामपि भगवतः रसानुभवम् अस्मभ्यं कारयितुं व्यासमहर्षिः इदम् आविश्चकार इति दृश्यते एतद् एतत् सर्वं भागवतस्य माहात्म्यम् अस्तु नाम भागवतं भगवतः लीलाः वर्णयति अवतारकथाः वर्णयति इत्यादि सर्वं समञ्जसं परन्तु तत्र ज्ञानं खलु प्रधानं ज्ञानम् इति परमं तत्र ज्ञानमिति निर्गुणब्रह्मसाक्षात्कारः इति अन्यत्र कथ्यते तर्हि अत्र भागवते निर्गुणब्रह्मसाक्षात्कारः इत्यादि न दृश्यते तर्हि कथं ज्ञानात् कैवल्यमिति अत्र सिद्ध्येत् इत्युक्ते तत्र शुकमहर्षिव्यधिन कश्चन सिद्धान्तोऽपि दर्शितः स च सिद्धान्तः इत्थं यत् नैष्कर्म्यमपि अच्युतभाववर्जितं न शोभते ज्ञानम् अमलं निरञ्जनम् इति तत्र दृश्यते तदेव न अन्यत्रापि नैर्गुण्यस्थापि रमन्ते उत्तमश्लोकलीलया इत्यपि दृश्यते आत्मारामाश्च मुनयः निर्ग्रन्थानुक्रमे कुर्वन्ति अहेतुकीं भक्तिम् इत्थम्भूतगुणो हरिः इत्यपि दर्शितम् तर्हि एतादृशश्लोकैः एतत् प्रदर्श्यते यत् साक्षात् शुकमुनिः आत्मज्ञानी निर्गुणब्रह्मणि रममाणः तथापि सः पूतनावधघट्टस्य कञ्चन श्लोकं शिष्यं का श्रुत्वा एतादृशः मधुरः रसपूर्णः श्लोकः कुत्र तते इति पृष्टवान् इति पूर्वं तदा भागवतस्य विषये ज्ञातमिति तदा व्यासमहर्षेः सकाशं गत्वा भागवतं पूर्णतः सः श्रुतवान् इति तर्हि शुकमहर्षिरत्र प्रमाणं यत् आत्मारामः सन्नपि निर्ग्रन्थः अपि हृदयग्रन्थिरपि भिद्यते हृदयग्रन्थिरितिवत् अहङ्काररूपः ग्रन्थिः पूर्णरूपेण भिन्नः तथापि उत्तमश्लोकलीलया आकृष्टः यथा आकृष्टचेता राजर्षिः यदधीतवान् इत्युक्तं तथा शुकमहर्षिरपि एवम् आकृष्टचित्तः बलाद् आगत्य भागवतकथां श्रुतवान् खलु अतः एतत् स्पष्टं यत् जीवन्मुक्तावस्थायामपि भक्तिरस्ति भक्तिर्भवति सा सहजावस्था इति सहजावस्था नाम ते तावत् मुक्ताः प्रापञ्चिकदृष्ट्या व्यवहारदृष्ट्या परन्तु भगवद्भक्तिरपि नश्यति इति न वक्तव्यं यतः भगवान् यदि नित्यः तर्हि भगवद्भक्तिरपि नित्या इत्येव खलु अतः तत्र तादृश्याम् अवस्थायामपि एतद् विद्यते इति एकं मनसि स्थापनीयम् अत एव वदति यः कश्चन भागवतं शृणुयात् भागवतकथां कर्णपेयां कुर्यात् शृण्वतः श्रद्धया नित्यं गृणतश्च स्वचेष्टितम् अर्थात् स्वचेष्टितं भगवच्चेष्टितं भगवत्लीलाः भगवदवतार कथाः भगवत्कर्म दिव्यं जन्म कर्म च मे दिव्यमिति उक्तवत् तथा शृण्वतः तथा श्रद्धया गृणतश्च कालेन नातिदीर्घेण भगवान् विशते हृदि इति एकत्र श्लोके वर्तते तर्हि भगवान् कालेन नातिदीर्घेण हृदयं प्रविशति इति तथा वयं पश्यामः सद्यो हृदि अवरुध्यते इत्यस्यैव
व्याख्यानमेतत्। तथा प्रविष्टः कर्णरन्ध्रेण, यदा भगवतः कथां सः शृणोति तर्हि सः भगवान् कर्णद्वारा हृदयं प्रविश्य स्वानां भावसरोरुहं, स्वानां तत् स्वकीयानां भावसरोरुहं, हृदयसरोरुहं प्रविश्य धुनोति शमलं कृष्णः। कृष्ण नारायणः सः स्वाम् अर्थात् स्वकीयानां मलं धुनोति। तथा सलिलस्य यथा सरित् इत्युक्तम्, अर्थात् यथा जलस्य मालिन्यं वर्तते तद् यदा धुनोति धूनयति, तथा श्रीकृष्णः कर्णद्वारा हृदयं प्रविश्य अस्माकं सर्वविधमपि मालिन्यं धुनाति। तथा शं पुष्णाति इत्यपि कश्चन अर्थो भवति। एवं तादृशं भागवतस्य एतत् अत्यन्तं महत्वपूर्णं स्वरूपं विद्यते। तत्र आत्मनः लक्षणान्यपि कथितानि नारदमहर्षिणा, यत्र सप्तमे स्कन्धे आत्मा नित्यः अव्ययः शुद्धः एकः क्षेत्रज्ञः आश्रयः अविक्रियः स्वदृग् हेतुरव्यापको असङ्गी अनावृतः इत्युक्त्वा एतैर्द्वादशभिर्विद्वान् आत्मनो लक्षणैः परैः। तर्हि आत्मा अस्ति किम् इति ये केचन पृच्छन्ति ते एवं वक्तव्याः, भागवतं पठ, तत्र आत्मलक्षणं भगवल्लक्षणं जगल्लक्षणम् इत्यादि सर्वमपि जानीहि, तदनन्तरं भगवद्विषये चर्चां कुरु इति वक्तव्यं। सः यदि एतादृशम् आत्मस्वरूपं जानीयात् तर्हि अवश्यमेव अहं मम इति असद्भावं देहादौ मोहजं त्यजेत्। तर्हि शरीरादौ मोहकारणेन जातम् अहं मम इत्यादि भावजातं सर्वमपि सः त्यजेत् इति उच्यते। एतादृशभागवतस्य यदा व्याख्यानं कर्तव्यमासीत्, किमर्थं व्यासमहर्षिस्तावत् आदौ सर्वं पुराणादिकं विरचय्य, तदनन्तरं महाभारतसात्वतसंहितां रचयित्वा, तदनन्तरं यदा भागवतरचनां कृतवान्, तर्हि अत्र व्याख्यानं विना एतादृशग्रन्थः अस्माकं बुद्धिं न प्रविशति। यतः एतादृशग्रन्थस्य आकलनं स्वयं प्रयत्ने कृते ज्ञायते कियत् कठिनमिति, आकलनं न भवति। यदि तत्र महान्तः आचार्याः नाभविष्यन्ति अस्माकं भगवत्स्वरूपमात्मं न प्राप्स्यति, एतादृशं महत्वम् अस्य। तर्हि व्याख्यानगम्यम् एतादृशं पुराणं, तत्र श्रीधरस्वामी इति कश्चन महान् मेधावी, अत्यन्तं शास्त्रज्ञः, उपासनापरः, विशिष्य श्रीकृष्णभक्तिपरः महात्मा व्याख्यानम् अरीरचत् रचितवान्। सः कुत्र आसीत्, कीदृशः आसीत्, कस्मिन् काले आसीत् इत्यादि विषये विभिन्नानि मतानि श्रूयन्ते। यथा तत्र गुजरात् देशीयः, गुर्जरदेशीयः इति केचन वदन्ति, बेङ्गाल् देशीयः इति अपरे वदन्ति, तत्र विशिष्य कश्चन महात्मा इदानीं वदति सतीश्चन्द्रः इति, सः सप्तदश संख्या मध्ये तिष्ठति सः, अर्थात् श्रीस्वामी कालात् आरभ्य सप्तदशमः एषः भवति इति आत्मनः विषये कथयति। तर्हि बेङ्गाल् देशेपि वदन्ति, तथा महाराष्ट्रदेशे विशिष्य केचन कथयन्ति महाराष्ट्रीयः आसीत् इति। काश्यां वासं कृत्वा तत्र भागवतस्य व्याख्यानं रचितवान् इति केचन काशी वास्तव्यं मन्यन्ते, केचन आन्ध्रदेशीयाः आन्ध्रदेशस्थं मन्यन्ते। तथा श्रीधरस्वामिनां जन्मस्थलविषये मतभेदो वर्तते, परन्तु एकं वयं पश्यामः, अधिकं तावत् गुजरात् देशीयः इति तत्र किञ्चित् मतं, परन्तु समयविषये एतद् वयं पश्यामः यत् विष्णुपुराणव्याख्या इति काचन व्याख्या रचिता श्रीधरस्वामिभिः। तर्हि श्रीधरस्वामिः विष्णुपुराणव्याख्या, भागवतव्याख्या, एवं व्याख्यात्रयमपि रचितम्। तत्र विष्णुपुराणव्याख्यारम्भे चित्सुखाचार्यः स्मृतः,
चित्सुखाचार्यः इति केवलाद्वैतसम्प्रदायिकः, वयं जानीमः चित्सुखाचार्यः इति. तर्हि इदानीं चित्सुखाचार्यः अनेन महोदयेन स्मृतः, चित्सुखाचार्यस्तावत् केवलाद्वि, अतः श्रीधरस्वामी केवलाद्वैती इति केचन कथयन्ति. तत् कथं, तद् सामञ्जस्यं किम् इति वयम् अग्रे द्रक्ष्यामः इति एकः पक्षः. तर्हि चित्सुखाचार्यस्य कालस्तावत् निश्चितः 1220 इति त्रयोदश शतककालः इति निश्चितः, अतः तदुत्कालीनः अयं महोदयः. परन्तु अधस्तात् इत्युक्ते वीरराघवस्वामिनां व्याख्याने श्रीधरीयव्याख्याखण्डनं दृश्यते, अतः एतस्मात् व्याख्यानात् पूर्वम् इति वक्तव्यम्. अतः चतुर्दशशतकात् पूर्वं त्रयोदशशतकात् अनन्तरमिति मध्ये. अत एव पी के गोडे महोदयः एनल्स् आफ् भण्डार्कर् ओरियण्टल् रिसर्च् इन्स्टिट्यूट् एकत्र पुस्तके एतस्य कालनिर्णयसमये स्पष्टम् एतत् 1350 to 1450 मध्ये कुत्रचित् भवितुम् अर्हति इति, तथा चतुर्दशशतकीयः इत्यत्र तु स्पष्टम्. इदानीम् अनया रीत्या कालोऽपि निश्चितः. परन्तु यदा काश्यां बिन्दुमाधवतीर्थक्षेत्रे वासं कुर्वद्भिः श्रीधरस्वामिभिः भागवतव्याख्या रचिता, तदनन्तरं बहुभिः पण्डितोत्तमैः स्वस्य सम्प्रदायानुसारं व्याख्याः रचिताः अनेकाः सन्ति, शतशः व्याख्याः उपलभ्यन्ते. तत्र काश्चित् टीकाः, काश्चित् व्याख्याः तत्र सन्त्येव. सम्प्रदायानुसारं, विशिष्टाद्वैतसम्प्रदायानुसारं, तथा शाङ्करसम्प्रदायानुसारं, चैतन्यसम्प्रदायानुसारं, वल्लभसम्प्रदायानुसारं व्याख्यानानि रचितानि. परन्तु तत्र प्रसिद्धानि तावत् अत्र श्रीधरीयव्याख्या इति एक, केवलाद्वैतानुसारम् उत शुद्धाद्वैतानुसारम् उत विशिष्टाद्वैतानुसारम् इति तत् किञ्चित् निश्चयम्. तत्र पुनः पश्यामः विशिष्टाद्वैतसम्प्रदायानुसारं वीरराघवीयव्याख्या विलसति तरां, तथा माध्वसम्प्रदायानुसारं विजयध्वजीयव्याख्या लभ्यते, तथा वल्लभसम्प्रदायानुसारं वल्लभाचार्यैः स्वयं रचिता काचित् व्याख्या अस्ति, तथा चैतन्यसम्प्रदाये अपि व्याख्या उपलभ्यते. स्वामिनारायणसम्प्रदाये इदानीं रच्यते इति श्रुतम्, एवं व्याख्यानानि उपलभ्यन्ते. तत्र श्रीधरीयव्याख्या बहुधा प्राथम्यं भजति, यतः एतस्य व्याख्यानस्य खण्डनं कुर्वन्ति, तथापि पठित्वा कुर्वन्ति, यतः कश्चन पन्थाः दर्शितः अनेन महोदयेन. अतः सर्वथापि श्रीधरीयव्याख्या श्रेष्ठा व्याख्या इति. एका आख्यायिका श्रूयते तत्र, किञ्चित् एवं कथा श्रूयते, चैतन्यचरितामृतमिति कृष्णदासेन रचितग्रन्थे एवं श्रूयते यत् चैतन्यमहाप्रभुः चतुर्दशशतकीयः, सः महोदयः वृन्दावनं गतवान् इति उत्तरदेशे, ओरिस्सा बेङ्गाल्तः, ओरिस्सातः. तत्र वल्लभाचार्याः समागताः आसन्, तस्मिन् समये काचित् चर्चा जाता. तदा वल्लभाचार्यैः किञ्चित् क्वचित् आत्मविश्वासेन स्यात् एवम् उक्तमिति पुरतः, यत् मया भागवतव्याख्या रचिता, सर्वथापि एषा व्याख्या व्याख्यानान्तरम् अतिशेते, यतः अस्मिन् व्याख्याने प्राक्तनव्याख्यानानाम् असामञ्जस्यं निरूपितं, विशिष्य श्रीधरव्याख्यायाः असामञ्जस्यं दर्शितमित्युक्ते. चैतन्यमहाप्रभुः अत्यन्तं खिन्नमनाः भूत्वा उक्तवान् इति, यत् अयं जगद्गुरुः श्रीधरस्वामी अयं कदापि अलीकं न भणति, तस्य व्याख्यानस्य हृदयम् अवगन्तव्यम्, अतः सः सर्वदा अनुसर्तव्यः. यः श्रीधरीयव्याख्याम् अनुसृत्य स्वव्याख्यां रचयति सा व्याख्या आदरपात्रं भवति इति चैतन्यमहाप्रभुः महता आदरातिशयेन श्रीधरीयव्याख्याविषये उक्तवान् इति चैतन्यचरितामृते दृश्यते. अतः सर्वथापि सम्प्रदायान्तरे एकस्य व्याख्यानस्य प्राशस्त्यं जेगीयते चेत् अस्माभिः बोध्यते
ఆఖ్యే భవితవ్యమిది. గూఢమపి లలితం మధురం తాదృశం వ్యాఖ్యానం శ్రీధరీయ వ్యాఖ్యానం. యదా మయా శ్రీధరీయ వ్యాఖ్యానం మదర్థం పఠితం తదనంతరం అధునా వ్యాఖ్యానార్థమపి దృష్టం తదా మయా అవలోకితం యత్ బహుత్ర అనేకేషాం శబ్దానాం అప్రసిద్ధానాం ప్రసిద్ధానాం చ శబ్దానాం అర్థః ప్రదత్తః. అతః కశ్చన కోశేవ నిర్మితో భూత్ తాదృశాః అర్థాః ప్రదత్తాః. అతః శ్రీధరీయ వ్యాఖ్యా పఠనేన బహూనాం కోశానాం పఠనేన అస్మాకం శబ్ద సమృద్ధి యథా భవతి తథా ఏకేన ఏకస్య వ్యాఖ్యానస్య అధ్యయనేన తాదృశమపి భవతి. అర్థాత్ అస్మాకం శబ్ద సమృద్ధి భవతి ఇతి ఏకం. తదనంతరం ఏకేచన గూఢార్థాః శబ్దాః భవంతి భాగవత శ్లోకానాం తే అర్థాః సహసా అస్మాకం బుద్ధిం న ప్రవిశంతి తాదృశ శ్లోకానామపి అర్థం వయం కథంచిత్ అవగంతుం శక్నుమః. తత్ కథమితి క్వచిత్ ఉదాహరణ ద్వారేణ అహం దర్శయామి. యతః స్వయం రుద్రోక్తాని అహం వేద్మి శుకో వేత్తి. రాజా వేత్తి వా న వా? శ్రీధర సకలం త్రీ మహాప్రభావతః ఉక్తవాన్ ఇతి. అతేవ ఆరంభే శ్రీధరీయ వ్యాఖ్యానస్య శ్రీధరాచార్యాః శ్రీ నృసింహస్వామినామేవ పవిత్ర స్మరణం కృత్వా స్వగ్రంథం ఆరభంతే. అతః శ్రీ నృసింహ ప్రసాదతః సర్వం జ్ఞాతవాన్ అయం వ్యాఖ్యాత ఇతి స్వయం రుద్రః. ఏతాదృశ శ్లోకాః బహుత్ర ఉపలభ్యంతే తదుక్తం. ఇదానీం వయం పశ్యామః అస్య సంప్రదాయః కః ఇతి. యతః అస్మాకం వేదాంతే కేచన సంప్రదాయాః దృశ్యంతే, శ్రీ సంప్రదాయః, రుద్ర సంప్రదాయః, కుమార సంప్రదాయః ఇతి. ఏవం అత్ర కః సంప్రదాయః? తర్హి కేచన వదంతి చిత్సుఖాచార్యస్య స్మరణం కృతవాన్. చిత్సుఖాచార్యస్తావత్ కేవలాద్వైతి శంకరాచార్య సంప్రదాయకః, అతేవ శ్రీధరాచార్యోపి కేవలాద్వైతి ఇతి ఆపాతతః తే భణంతి. పరంతు తదర్థం వ్యాఖ్యే తావత్ అస్మాకం కథనం అసమంజసం భవేత్. అతః వ్యాఖ్యానస్య అధ్యయనేన అస్మాకం పురతః ఏతత్ తిష్ఠతి యత్ విశిష్య తత్ర తత్ర క్వచిత్ వ్యాకరణానుసారం, క్వచిత్ బ్రహ్మసూత్రానుసారం, క్వచిత్ స్వసంప్రదాయానుసారం అర్థవివరణ సమయే శ్రీధరస్వామిభిః యాదృశం కౌశలం దర్శితం తత్ సర్వథాపి అననుకార్యం తాదృశం. అహమత్ర దర్శయామి యత్ ఆరంభే ఏవ ధర్మ ప్రోజ్జిత కైతవోత్ర ఇది దర్శితం ఖలు. తత్ర వాస్తవం వస్తు శివదం యుక్తం ఖలు. తర్హి వాస్తవం ఇత్యస్య శబ్దస్య అర్థకరణ సమయే శ్రీధరస్వామిభిః కిం దర్శితమితి కించిద్ అస్మాభిః ఆకలనీయం. కిముక్తం శ్రీధరస్వామిభిః? అత్ర వాస్తవం వస్తు శివదం తాపత్రయోన్మూలనమితి. వాస్తవం ఇత్యత్ర ప్రథమం తావత్ పరమార్థతయా వస్తు పారమార్థికం వస్తు ఇది దత్తం. అథవా ఇత్యుక్త్వా పునశ్చ ఏకం వ్యాఖ్యానం కృతం. తత్ కథం? ఉక్తం వాస్తవం ఇది ఏక ఏవ శబ్దః. వాస్తవమితి ఏక శబ్దః, పరంతు సహ శబ్దః అర్థత్రయం దదాతి ఇత్యుక్తం. జీవః జగత్ అనంతరం మాయా ఇది త్రయమపి ఏకైన శబ్దేన. తత్ కథమితి అహం దర్శయామి. కిం వదతి తత్ర వేద్యం వాస్తవమత్ర వస్తు శివదం ఇది ఏకముక్తం. తత్ర వదతి వాస్తవం ఇది నపుంసకం అనపుంసకేన స్యాత్ అన్యతరస్యామితి ఖలు ఏకశేష ఏకశేష. వాస్తవం ఇత్యత్ర ఏకశేష కృతః. యథా శుక్ల పటః శుక్లం వస్త్రం శుక్లా హరితకి కిమపి సర్వం మిలిత్వా శుక్లాని ఇతి నపుంసకే భవతి ఇతి. తథా అత్ర యది వాస్తవం ఇతి నపుంసకే భవతి ఏకశేష కృతః. కథం? అత్ర వాస్తవః జీవః, వాస్తవీ మాయా, వాస్తవం జగచ్చ ఇతి తత్ర వ్యాఖ్యాతం. ఏతేన జ్ఞాయతే యత్ జగత్ వాస్తవమితి
शङ्करसम्प्रदाये अस्ति किम्? नास्ति खलु. अतः यदि स्पष्टमेव अभिदधाति, यदि व्याख्याता स्वयमेव तादृशं व्याचक्षीत, तर्हि सः कथं वा शङ्करमतानुयायी स्याद् इति मम प्रश्नः. अतः वास्तवं जगत्, वास्तवः जीवः इति एकस्य शब्दस्य व्याख्यानकरणसमये यदि व्याख्याता स्वयम् अभिदधाति, तर्हि स्पष्टमेव तन्मतानुयायी नास्ति इति तु प्रतीयते. तर्हि कस्य मतस्य अनुयायी? अत्र पुनः प्रश्नः. यतः तत्र सम्प्रदायान्तरे अपि एवं स्वीकुर्वन्ति, जीवस्य सत्यत्वं, एतस्य जगतः सत्यत्वं स्वीकुर्वन्ति. माया इति तु यथा शुद्धाद्वैते स्वीकृतं, माया इति तु भगवतः शक्तिः इति, तथैव श्रीधरस्वामिभिः स्वीकृतं. तद् बहुत्र उपवर्णितमपि. विशिष्य जीवलयः यत्र वर्णनीयः, जीवस्य लयः कथं? जीवः ब्रह्म एव खलु. तर्हि यदि जीवः ब्रह्म, तर्हि जीवस्य लयः कुत्र? तत्र श्रीधरस्वामिभिः एवं व्याख्यातं यत् अत्र स्वसंस्काररूपेण शक्तिरूपेण अवस्थितिः इत्येव. तर्हि किं भवति? तत्र शङ्करसम्प्रदायानुसारं व्याख्यानं न कृतमिव भाति. तर्हि केचन वदन्ति अयं महोदयस्तावत् विष्णुमतानुयायी, विष्णुस्वामी इति. विष्णुस्वामी इति कश्चन सर्वज्ञभाष्यम् अधीरचत् इति श्रूयते, ब्रह्मसूत्राणां भाष्यं रचितवान् इति. परन्तु तद्भाष्यं नोपलभ्यते. तथापि तद्भाष्यानुसारम् अन्यत्र विचारः कृतः, ब्रह्मसूत्राणां विचारः कृतः एवं. तर्हि सः विष्णुस्वामी तावत् रुद्रसम्प्रदायः, रुद्रसम्प्रदायः. तर्हि किं भवति? यदि श्रीधरस्वामी विष्णुस्वामिनः विचारम् अनुसरति, विष्णुस्वामी तावत् रुद्रसम्प्रदायी, तर्हि अन्ततो गत्वा एतद् बार्बरा लाजिक्